श्री महागणपतये नमः ॐ श्री महागणपतये नमः ॐ अस्य श्री महागणपति सहस्रनामस्तोत्र मन्त्रस्य महागणपतिः ऋषिः अनुष्टुप्छन्दः महागणपतिर्देवता

ष्ट्रो वक्रतुण्डो गज वक्त्रो महोदर लम्बुदरो धूम्रवर्णो विकटो विघ्ननायक सुमुखो दुर्मुखो बुद्धो विघ्नराजो भी गजानन भीमः प्रमोद आमोद शूरनन्दो मदत्कटरम्बरः शम्भुर्लम्ब कर्णो महाबल नन्दनोलम्पटो भीरुघनादो गणञ्जय विनायको विरूपाक्षो धीरशोरोपरप्रद महागणपतिर्बुद्धिप्रिय क्षिप्रसादन रुद्रप्रियो गणाधक्षो भूमपुत्रोऽघनाशन कुमारगुरुरीशान पुत्र मूषकवा सिद्धः सिद्धिविनायक अभिघ्नस्तु गुरुसिंहवाहनो मोहिनी प्रिय कटं कटो राजपुत्र सालक सम्मितो मित कुष्मण्ड साम सम्भुतिर्दुर्जयो दुर्जयो जय भूपतिर्भुवनपतिर्भूतनं पतिरभ विश्वकर्ता विश्वरूपो निधिकवीरं रुषभो ब्रह्मणां ब्रह्मणस्पति ज्यष्टराजो निधिपतिर्निधिप्रिया पतिप्रिया विरन्माय पुरान्तस्थ सूर्यमण्डलमध्यगा हरि ध्वस्तसिन्धुशलिलः पुष दन्त केली की मुक्ति दह केलिबूतूकी मुक्तिदहकुलपालनः किरीटी कुण्डलीहारी वनमाली मनोमय वैमुख्यः तदैत्यश्रीपादः तीतक्षिति दुःस्वप्नो हृत्प्रसा नो गुणीनाद प्रतिष्ठितः स्वयुपः सर्वनेत्राधी वीरासनाशय पीतम्बरः खण्डराधः खण्डेन्दुकृतशेखरः कृत दश नो भालचन्द्रश्चतुर्भुजः

शम्भुभक्त्रोद्भवः शम्भुकोपः शम्भुहास्य भुः शम्भु तेजः शिवशोकहारि गौरी सुखावः उम्भङ्गमलजो गौरी तेजभुः स्वधुनि भवः यज्ञकायो महानादो गिरिवस्माशुहाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुश्रुतिः ब्रह्मांड कुंभ शिद व्योम भाल सत्या शिरो रुह जग चन्म लयुन मेश नीमेश अग्नियर कसो मद्रुक गिरिन रैकार धर्मा धर्मस्च साम ब्रुहित ग्रहर का सदशनो बाणी जिवह बासव नाशित कूला चलंग सहस का भंट रुद्र शिरो धरह नदी संस्थिताकारो ब्रह्मविद्यामरुत्कटिः व्योमनाभिः श्रीहृदयो मेलु पृष्ठोर्नवोदरः यक्ष गन्धर्वक्षिनरमानुषः पृथ्वी कोटिः सृष्टिलिङ्गः शैलरूकः पातलजङ्घुमोनिपत्कालङ्गुष्टयिनुः ज्योतिर्मण्डललाङ्गुलो हृदयालां निश्चलः हृत्पद्मा कर्णि काशाली सरोवरः सद्भक्तध्याननिगणः भुजवारी निवारितः प्रतापी कश्यपसूतो गणपोभिष्ट धार्मिकः स्योजः प्रथमः प्रथमेश्वरः चिन्तामणि द्विपपतिः कल्पद्रुमो वनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्रशिरो ज्वालिनी मौलिलालितः नन्दानन्दितपीठ शिरभोगदाभूषिताशनः सकामादायिनीपीठः सूरदुग्रासनाश्रयः तेजोवतिशिरो रत्नं सत्यनित्या सर्वसत्यं भुजाश्रयः लिपि पद्मासनाधारो बन्दिधामो त्रयाश्रयः उन्नता प्रापदूढसंवृत्तपार्षणिका पीनजङ्घः शिष्टजानुः स्थूलरुः प्रकटिः निम्ननाभिः स्थूलकुक्षि पीनभक्ष्या बृहद् भुजः पीनस्कन्दः कम्बुकण्ठो लम्बुश्च लम्ब भग्नबामारदस्तुङ्गो महाहनु द्रष्टनेत्रात्रयः सुर्पकर्णुनिवीडमस्तकः स्तव काकारकुम्भाग्रो रत्नमौलिनिरङ्कुशः सर्पहारकटिसुत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवयकाङ्गदः सर्पकक्ष्योदराबन्धः सर्पराजो भरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तक्षणो रक्तकारो रक्ततालश्च श्वेतः श्वेताम्बरधरः श्वेतमाल्यविभूषणः श्वेतपत्ररुचिरः श्वेता श्वेतचामरबीजितः सर्ववयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वभारणशोभाशोभासमन्वितः ूली चक्रपाणिः सरोजिभृत पाशी धृतोत्पलः शाली मञ्जरी भृत कल्पबल्लीधरो विश्वाभय दैकाकरो वशी अक्षमालाधरो ज्ञानमुद्रवान्मुद्गरायुध मातुलिङ्गाधरश्च्युता कालिकामृत् कुठारवान् पुष्करस्थ स्वरणघटीपूरणरत्नाभिवर्षतः भारती सुन्दरी नाथो विनयकारति प्रियः महालक्ष्मी प्रियता महालक्ष्मीप्रियतामहसिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वाङ्गो दक्षिणो मा महेश्वरः महीबराह वामाकोदर्पश्चिमः आमोदमोदजनः सप्रमोद प्रमोज्जनः समेधिता समृद्धि प्रवर्तकः ख्य सुमुखः कान्ति कन्दलिताश्रयः मननापत्यश्रिताङ्घ्रीकृतदौर्मुख्यदुर्मुखः विघ्नसम्पल्लवो भग्नसेवं निद्रा मदद्रवः विघ्नकृन्निघ्नचरणो द्राविणी शक्तिसत्कृतः तीव्रप्रसन्नयनो ज्वालिनी पालितैक मोहिनी मोहन भोगदायिनी कान्ति मण्डितः स्वामिनीकान्तभक्त्र श्रीरधिश्चिता वसुन्धरः वसुन्धरामदोन्न महाशङ्खानिधिप्रभुः सुमति मौलि महापद्मानिधिप्रभुः सर्वसद्गुरुसंसेभ्यः स्वस्ति हृदाशयः ईशानूर्ध देवेन्द्र शिख पवानन्दनः प्रत्यग्रनयानो दिभ्यस्त्रानंगयोगविः। ऐल्यवताधि ऐरावतादि is your foot, so you are afraidِ बछ्रध्यस्त्रापरिवारो गंचन्द परिवारो वीजया वीजया बह अजिता चीता नित्य नित्यावतंशितः। नित्या कृतोल्लासः सौन्द्रि सौन्दर्यमण्डितः अनन्तानन्त सुखदः सुमङ्गल सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति प्रियशक्तिनिषेवितः सुहंशितः पदो ललिता ललिताश्रयः कामिनी कामनः कामालिनीलितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्ता पदोवाचा सिद्धभागीश्वरीपतिः नलिनीतामुखो वामा रामज्येष्ठा मनोरमः रौद्रिमुद्रितपादाब्जो जननत्राणः स्वाहा शक्तिः सकीलकः अमृताभिः कृतावासो मदघुरुणीतलोचनः उचिष्ठगण उचिष्ठगणेश गणनायकः सर्वकालिकसंसिद्धिर्नित्यशैवो दिगम्बरः अनपायो नन्तदृष्टिर्प्रमेयोजरामरः अनाविलो प्रतीरथो यच्युतो मृदमक्षरम् धरो नाम यो मलः अमघो सिद्धिरद्विता मघोरो प्रमिताननः बलग्नो व्यक्तलक्षणः आधारपीठ आधार ीरिक्षु चापानि चापा सेवितः समान इन्द्रगोपासमान श्रीरिन्द्रलीला समद्युतिः इन्दि श्यामा निर्मलः इदं प्रिया इडभागा लीला धामेन्द्रिरा प्रियः इक्षिघ्नविध्वंसी इति कर्तव्य त्यक्सितः इशाना मोली रिषाना इशाना शूत यितिहा इसना त्रय लिया कल पान्त इहा मत्र भिवर्जित पंद्र उढ्रुण। भुर्ण मोली रुण्डेर कबली प्रिया उनथा नंद उत्तुंगा उदरा

कर्मसाक्षी कर्मकर्ता कर्म कर्मफलप्रदः कर्म कर्म कलम्बोलकाकारः कर्म कुस्मण्डगनायकः का कारुण्यदेह कपिल का कथकटिभृखड्ग का का प्रियखड्गस्थाख हा। निर्मलः हल्बटृङ्गीलयः खट्मङ्गी खादुरासः

पतिचिंतामणि चरवण लालश छंदस छंदो बपुछन्दो दुर्लभक्ष छंद विग्रह जगदियोनी जगत्साक्षी जगदीशो जगन्मय जपोजापा परो जप्यु जिह्वा सिंहासन प्रभु जलछालुल्ल सद्दानलंकरी भमराकुला झंकार spars

दक्षयज्ञ प्रमोदनुदातदानवमोहनः दयिव्यविभवो दण्डनायकः दन्तप्रभीन्नभ्रमालो दैत्यंशलग्नद्विपघटो देवजाकृतः धन धन्यपतिर्धन्यो ध्यानरोधारणीधरः ध्यानैक प्राकटो धेयो ध्यानं ध्यानपरायणः नन्द्यो नन्दी नादमध्य प्रतिष्ठितः निष्कयो निर्मलो नित्यो नित्यनित्यो निरामयः व्योम परं धाम परमात्मा परं पदम् परात्परः पशुपतिः पशुपाशाविमोचकः पूर्णनन्दः परानन्दः पूरणपुरुषोत्तमः

लक्ष्मीको भद्रो भयापः भगवान् भक्तिशूलाभो भूति भूतिरो भूतिभूषणः भव्यो भूतानयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमाभ मनोरमः मेखलावान् मन्द्रगातिर्मतिमत्कामलिक्षणः महाबालो महावीर्यो महाप्राणो महामनः यज्ञो यज्ञपतिरप्तयज्ञो यज्ञो गम्यो यज्ञिको यज्ञको रसरस्यो रञ्जको रावणार्चितः रक्षो रक्षा करो रत्नगर्भोराज्य सुखप्रदः लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः ज्ञानप्रियो लोक विश्रुतः गोचरः विकर्ता विश्वतः चक्षुर्विध वामदेवो विश्वनेता बज्री वज्रनिवारणः विश्वबन्धन विष्कम्भाधारो विश्वेश्वर प्रभुः सप्त ब्रह्म प्राप्यः शम्भुशक्तिर्गणेश्वरः शस्त्रशिखाग्रनीलायः शिखरीश्वरः षडु कुसुमसीषडधारः षडक्षरः संसार वैद्यः सर्वज्ञ सर्व भेज भेषिस्थितिलय क्रीडः सूरपुञ्जर भेदनः सिन्दुरिता महाकुम्भः सदा सद्व्यक्तिदायकः साक्षिसमुद्रमाधारः स्वसंवेद्यः स्वदक्षिणः

प्रदो विभवदो भुक्ति मुक्ति फळप्रदः आभिरुप्य करो वीरा स्रीपदो वीजय प्रदः सर्मवस्य करो गर्भदोस आपुत्र पोत्रदः मेधादः किर्तिदः शोका हारि दौर्व्याक्यनाशनः प्रतिभादी मुखस्तम्भो रुस्ट पराभीचार शामनो दुख्ध भन्जन कारकः लबस्त्रूटि हिकलापास्था निवे सस्तत्परहक्यनः घटि भूहुर्तं प्रहारो दीवनक्त महर्निशं पक्षो माशो यनंग युगं कल्पो महालयं राशिस्था राति थिर्योग वारह परणं शकं लग चक्रं मेरु सप्तर्षयो ध्रुव राहु कविर्जीवो बुधो शशि शशिरविः कालः सृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत् मूलभूग् मरुद्यो विष्णु शिवो रुद्र ईशः सदा शिवः यक्ष रक्षं किं भवद्भवः सङ्ख्यं पातञ्जलयोगः पूरणानि श्रुतिस्मृतिः वेदङ्गानि सदाचारो मी न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्य ैखणसं भागवतं शाश्वतं भैरवशासनं शाक्तं वैनायकं सौरं जैनमार्हत संहिता सदा सद्व्यक्तमव्यक्तं सचितानां चेतनं बन्धो मोक्ष्य सुखं भोगो योग सत्यमणुर्महान् स्वस्ति हुं फट् स्वधा स्वाहा स्रौ षड् वौ षड् वसड् नमः ज्ञानं विज्ञानमानन्दो बुधः सम्भिच्छमो यमः एका एकाक्षराधार एकाक्षर द्विरूपो द्विभुजो द्विक्षो द्विरधो द्विपरक्षकः द्विमधुरो त्रिगुणात्मा त्रिलोपादि त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः चतुर्विधोपायामयश्चतुर्वर्णाश्रमाश्रयः चतुर्विधा ब्रुती परी, ब्रुती चतुर्थी ी पूजनप्रीतश्चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चस्य पञ्चकृत्यकृ पञ्चधारः पञ्चवर्णः पञ्चक्षरपरायणः

अष्ट शक्ति समृद्ध श्रीरष्टायक अष्टपीठोपीठ श्रीरमावृतः अष्टभैरवसेव्योष्टोष्ट अष्टचक्रस्फुरमूर्तिरष्टद्रव्य निध्यानुशासित नवद्वारा पुराधारो नव धारानिकेतनः नव नारायणस्तुत्यो नव सेवितः नवनाथ महानाथो नवनागविभूषणः नागाविभूषणः नवरत्नविचित्राङ्गो नव शक्तिशिरोधृ दशात्मको दशभूजो। भुजो दश दिक्पतिवन्दितः दश दश प्राणो दशन्द्रियनियामकः दशाक्षर महामन्त्री दशशापि विग्रह एकादशीरुद्रे स्नुता एका ोदण्ड दोर्दण्डो द्वादशान्त निकेतनः त्रयोदशाभिधाभिन्ना विश्वदेवाधिदैवतं चतुर्दशेन्द्रभरदश्चतुर्दश मनुप्रभुः चतुर्दशाधिविद्याढ्यश्चतुर्दश सा जगत्प्रभुः सामपञ्चदशः पञ्चदशी शीतांशु निर्मलः षोडशाधारीलयः षोडश स्वरमातृकः

पञ्चविंशत् च पुरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महारदः षट्त्रिंशत् तत्त्वसम्भूतिरष्टत्रिंशत् कलातनुः

अष्टषष्टि महातीर्थक्षत्रभैरवभावनः चतुर्नवति मन्त्रात्माधिक प्रभुः शतानन्दः शत ज्योतिः शतपत्राय तीक्ष्णः शतानिकः शतमाखः शत धारावयुधः सहस्रपत्र नीलायः सहस्र फणभूषणः सहस्रशिष्यपुरुषः सहस्राक्ष सहस्र

प्रतीकाशः कोटि चन्दंशु निर्मलः शिवभवा धुश्च कोटिविनायकधुरन्धरः प्राणत त्रयस्त्रिंशत्कोटिसूरश्रेणीप्राणतपादुकः bye